ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो गत्वा अत्यतिष्ठदशाङ्गुलम् पुरुषमिवेदं सर्वं यद्भूतं यच्च भव्यम् उदामृतस्वशेषाणः यदन्येनातिरोहति एतावानस्य महिमा अधो जायागश्च पुरुषः आलोस्य विश्वभूतानि विवादस्यामृतं दिवे विवादो उदयपुरुषः आलोस्ते आपवाद्गुणा ततो विश्वन्यग्रामत् शासनानशतेन मे तस्मात् विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चातो विमतो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्मविमश्चर्दवे सप्ताश सन्वनिदयः विसर्गसमिदत्वता देवायज्ञं तन्वानः अवदन् पुरुषं पशुं तं यज्ञं वैदिशे प्रवशन्न पुरुषं जातमग्रता तेन देवा अयजन्त आर्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः संवृतं वृषराज्यं वसुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् याजः सर्वभूतः रजसामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्व अजायन्त एके चोपदाततः गावो जज्ञिरे तस्माज्जायवयः गतिदा विकल्पयन् मुखं किमस्य तौ बाहुरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यकृतः ऊरो ददस्य यद्वैश्यः पद्व्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो मुखादिन्द्रश्चक्षुश्च प्राणद्वारयजायत नाभ्या असिरन्तरिक्षं शीर्षोदौ समवर्तत पद्भ्या भूमिर्दिशाशोषात् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमतस्तुपारे सर्वाणि भूतानि विचित्य धीरः नामानि कत्वा विवदन्त्यदास्ते विद्वान् प्रतिष्ठस्तः विद्वानमृतः इह भवति नाम्यं पन्थ अयनाय विद्यते यज्ञेन तानि धर्माणि प्रथमानि आसन् देहानायमहिमानः सृज्यते यत्र पूर्वसादाद्याः आद्यसम्भूतपृथिवीरसाश्च विश्वकर्मणः समवर्तकाले तस्य ऋष्या बीजाय वेदाहमेतं पुरुषं महान्तम् आदिवर्णं तमस्सपरस्तात्
विद्वानं व्रत इह भवति नान्यपन्थाविधेयनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचिनां पदमिच्छति वेदसः यो देवेभ्यः अतत्वे यो देवानां पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये व्रजं रामं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्वान् तस्य देवा आनस्तस्य पार्श्वे नक्षत्राणि रोहाणि रूपम् इष्टं मनीषाणाम् अमं मनीषाणाम् सर्वं मनीषाणाम् ॐ तच्चयो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीस्तु नः नो अस्तु विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः।